सहरसि भक्त्या विहरसे सुधाधारा सारै चरणयुगलान्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टमलयां समात्मानं कृत्वा स्वविशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठै शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूला प्रकृतिभिः चतुश्चत्वारिंश वसुदलकलाश्रुतिवलया त्रिरेकाभिः सार्धं तव शरणकोना परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं रवीन्द्रः कल्पन्ते कथमपि विरिञ्चि प्रहृदयः यदा लोकोऽसुख्या अमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीं नरं वर्षीयां नयनविरसं नर्मसुजडं तव